श्रीहरये नमः। अथ पञ्चदशोऽध्यायः। श्रीशुक उवाच, ततश्च पौगण्डवयश्रुतौ व्रजे बभूवतुस्तौ पशुपालसम्मतौ गाश्चारयन्तौ सखिभिः समं पदैः बृन्दावनं पुण्यमतीव चक्रतुः तन्माधवो वेणुमुदीरयन्वृतो गोपैर्गृणद्भिः स्वयशोबलान्वितः पशून् पुरस्कृत्य पशव्यमाविशत् विहर्तुकामः कुसुमाकरं वनं तन्मञ्जुघोषालिमृगद्विजाकुलं महन्मनः प्रख्यपयः सरस्वता वातेन जुष्टं शतपत्रगन्धिना निरीक्ष्यरन्तुं भगवान्मनोददे स तत्र तत्रारुणपल्लवश्रिया फलप्रसूनोरुभरेण पादयोः स्पृशच्छिकान् वीक्ष्य वनस्पतीन् मुदा स्मयन्निवाहाग्रजमादिपूरुषः। श्रीभगवानुवाच, अहो अमी देववरामरार्चितं पादाम्बुजं ते सुमनः पलार्हणं नमन्त्युपादाय शिखाभिरात्मनः तमोपहत्यै तरुजन्म यत्कृतं एते लीनस्तव यशोखिल लोकतीर्थं गायन्त आदिपुरुषानुपदं भजन्ते प्रायो अमी मुनिगणा भवदीय मुख्याः गूढं वनेऽपि न जहत्यनघात्मदैवं नृत्यन्त्यमी शिखिन इड्यमुदा हरिण्यः कुर्वन्ति गोप्य इव ते प्रियमीक्षणेन सूक्तैश्च कोकिलगणा गृहमागताय धन्यावनौकसय्यान् हि सतां निसर्गः धन्येयमद्यधरणि तृणवीरुधस्त्वत् पादस्पृशो द्रुमलतः करजाभिमृष्टाः नद्योद्रयः खगमृगाः सदयावलोकैः गोप्योऽन्तरेण भुजयोरपि यत्स्पृहा श्रीः। श्रीशुक उवाच, एवं बृन्दावनं श्रीमत् कृष्णः प्रीतमनाः पशून् रेमे सञ्चारयन्नद्रेः सरिद्रोदः सुसानुगः क्वचिद्गायति गायत्सु मदान्धालिष्वनुव्रतैः उपगीयमानचरितः स्रग्वी सङ्कर्षणान्वितः क्वचिच्च कलहंसानाम् अनुकूजति कूजितम् अभिनृत्यति नृत्यन्तं बर्हिणं हासयन् क्वचित् मेघगम्भीरया वाचा नामभिर्दूरगान् पशून् क्वचिदाह्वयति प्रीत्या गोगोपालमनुज्ञया चकोरक्रौञ्च चक्राह्व भारद्वाजांश्च बर्हिणः अनुरौति स्म सत्त्वानां भीतवद्व्याघ्रसिंहयोः क्वचित् क्रीडापरिश्रान्तं गोपोत्सङ्गोपबर्हणं स्वयं विश्रमयत्यार्यं पादसंवाहनादिभिः नृत्यतो गायतः क्वापि वल्गतो युध्यतो मिथः गृहीतहस्तौ गोपालान् हसन्तौ प्रशशंसतुः क्वचित् पल्लवतल्पेषु नियुद्धश्रमकर्षितः वृक्षमूलाश्रयश्चेते गोपोत्सङ्गोपबर्हणः पादसंवाहनं चक्रुः केचित्तस्य महात्मनः अपरे हतपाप्मानो व्यजनैः समवीजयन् अन्येतदनुरूपाणि मनोज्ञानि महात्मनः गायन्ति स्म महाराज स्नेहक्लिन्नधियः शनैः। एवं निगूढात्मगतिस्वमायया गोपात्मजत्वं चरितैर्विडम्बयन् रेमे रमालालितपादपल्लवो
ग्राम्यैः समं ग्राम्यवदीशचेष्टितः श्रीदामानामगोपालो रामकेशवयोः सखा सुबलस्तोककृष्णाद्या गोपाः प्रेम्णेदमब्रुवन् राम राम महाबाहो कृष्णादुष्टनिबर्हणा इतो विदूरे सुमहत् वनं तालालिसङ्कुलं फलानि तत्र भूरीणि पतन्ति पतितानि च सन्ति किं त्ववरुद्धानि धेनुकेन दुरात्मना सोतिवीर्योऽसुरो राम हे कृष्णाकररूपदृक् आत्मतुल्यबलैरन्यैः ज्ञातिभिर्बहुभिर्वृतः तस्मात् कृतनराहारात् भीतैर्नृभिरमित्रहन् न सेव्यते पशुगणैः पक्षिसङ्गैर्विवर्जितं विद्यन्ते अभुक्तपूर्वाणि फलानि सुरभीणि च एष वै सुरभिर्गन्धो विशूचीनोऽवगृह्यते प्रयच्छतानि नः कृष्ण गन्धलोभितचेतसां वाञ्छास्ति महती रामा गम्यतां यदि रोचते एवं सुहृद्वचः श्रुत्वा सुहृत्प्रियचिकीर्षया प्रहस्य जग्मतुर्गोपैः वृतौ तालवनं प्रभु बलः प्रविश्य बाहुभ्यां तालान् सम्परिकम्पयन् फलानि पातयामास मतङ्गज इव ऊजसा फलानां पततां शब्दं निशम्यासुररासभः अभ्यदावत्क्षितितलं सनगं परिकम्पयन् समेत्य तरसा प्रत्यक् द्वाभ्यां पद्भ्यां बलं बली निहत्यो रसिका शब्दं मुञ्चन् पर्यसरत्खलः पुनरासाद्य संरब्धः उपक्रोष्टा पराक्स्थितः चरणावपरौ राजन् बलाय प्राक्षिपदृशा सतं गृहीत्वा प्रपदोः भ्रामयित्वैकपाणिना चिक्षेपतृणराजाग्रे ब्राह्मणत्यक्तजीवितं तेनाहतो महातालो वेपमानो बृहच्चिराः पार्श्वस्थं कम्पयन् भग्नः स चान्यं सोऽपि चापरं बलस्य लीलयोत्सृष्ट खरदेहहताहताः तालाश्च कम्पिरे सर्वे महावातेरिता इव नैतच्चित्रं भगवति ह्यनन्ते जगदीश्वरे ओतप्रोतमिदं यस्मिन् तन्तुष्वङ्गयतापटः ततः कृष्णं च रामं च ज्ञातयो धेनुकस्य ये क्रोष्टारोभ्यद्रवं सर्वे संभ्रब्दा हतबान्धवाः तांस्तानापततः कृष्णो रामश्च नृपलीलया गृहीतपश्चाच्चरणान् प्राहिणोत्तृणराजसु फलप्रकरसङ्कीर्णं दैत्यदेहैर्गतासुभिः रराजभूसतालाग्रैः घनैरिव नभस्थलं तयोस्तत्सु महत्कर्म निशाम्य विबुदादयः मुमुचुः पुष्पवर्षाणि चक्रुर्वाद्यानि तुष्टुवुः अथ तालपलान्यादन् मनुष्या गतसध्वसाः तृणं च पशवश्चेरुः हतधेनुककानने कृष्णः कमलपत्राक्षः पुण्यश्रवणकीर्तनः स्तूयमानोऽनुगैर्गोपैः साग्रजो व्रजमाव्रजत् तं गोरजश्चुरितकुन्तलबद्धबर्ह वन्यप्रसूनरुचिरक्षणचारुहासं वेणुं क्वणन्तमनुगैरनुगीतकीर्तिं गोप्योदिदृक्षितदृशोऽभ्यगमन् समेताः पीत्वा मुकुन्दमुखसारघमक्षिभृङ्गैः तापं जहुर्विरहजं व्रजयोषितोऽह्नि तत्सत्कृतिं समधिगम्य विवेशगोष्ठं सव्रीडहासविनयं यदपाङ्गमोक्षं तयोर्यशोदारोहिण्यौ
पुत्रयोः पुत्रवत्सले यथा कामं यथा कालं व्यधत्तां परमाशिषः गताध्वानश्रमौ तत्र मज्जनोन्मर्दनादिभिः नीवीं वसित्वा रुचिरां दिव्यस्रग्गन्धमण्डितौ जनन्युपहृतं प्राश्य स्वाद्वन्नमुपलालितौ संविश्य वरशय्यायां सुखं सुषुपतुर्व्रजे एवं स भगवान् कृष्णो वृन्दावनचरः क्वचित् ययौ राममृते राजन् कालिन्दीं सखिभिर्वृतः अथ गावश्च गोपाश्च निदाघातपपीडिताः दुष्टं जलं पपुस्तस्याः तृषार्ता विषदूषितं विषाम्बस्तदुपस्पृश्य दैवोपहतचेतसः निपेतुर्व्यसवः सर्वे सलिलान्ते कुरुद्वः वीक्ष्यतान् वै तथा भूतान् कृष्णो योगेश्वरेश्वरः ईक्षयामृतवर्षिण्या स्वनाथान् समजीवयत् ते सम्प्रतीतस्मृतयः समुत्थाय जलान्तिकात् आसन् सुविस्मिताः सर्वे वीक्षमाणाः परस्परम् अन्वमं सततद्राजन् गोविन्दानुग्रहेक्षितं पीत्वा विषं परे तस्य पुनरुत्थानमात्मनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे धेनुकवदो नाम पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।